Radhe Krishna. Om Shri Gurubhyo Namaha. Sriman Narayaneeyam Dashakam number 21. Navavarshani Saptadvipadayascha. Tune Mokshagni. मध्योद्भवे भुवयिलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रबाजी शर्वेण मन्त्रणुदिभिः समुपास्यमानं शङ्कर्षणात्मकमधीश्वरसंश्रये त्वां भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमाणं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिवेश्यमाणम् उत्तुङ्गशान्ततवलाकृतिमेकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम्। वर्षे प्रदीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणं तस्याः प्रियाय त्रिदकामतनुं भजे त्वम्। रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृतकर्मडकामडाङ्गं संसेवते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मन्। किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुदिप्रभेदैः तं श्राग्रकृष्टगणभृष्टकरिष्टवष्मां त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते। यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजां सीतापि रामपरमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतकण्ठमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसकः परिपाहि भूमन्। प्लाक्षेकरूपमयि शाल्मक इन्दुरूपं द्वीपे भजन्ति कुशनामनिवन्निरूपं क्रौञ्चेम्बुरूपमत वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करणाम्नि लोकाः। सर्वैर्ध्रुवादिबिरुडुप्रकरैर्गृहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महताम् उपास्यः सन्ध्यासुरुन्दिनरकं मम सिन्धुशायिन्। पादाळमूलभुविशेषधनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगतान् गुरुगेहनाथ। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। राधेकृष्ण।